गमनार्थं सुरक्षसां कुरु घण्टारवं तत्र देवताह्वानराजनम् इति घण्टानादं कृत्वा अपसर्पन्तु ते भूता ये भूता भूमिसंस्थिताः ये भूता विघ्नकर्तारः ते नश्यन्तु शिवाग्नया अपक्रामतु भूताद्याः सर्वे ते भूविभारकाः सर्वेषाम् अविरोधेन पूजा कर्म समारभे ओमापूज्योतिरसो अमृतं ब्रह्म भूर्भुवस्सु वरो पूर्वोच्चरित एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ ममोपाप्त समस्त दुरितक्षयद्वारा श्री परमेश्वर प्रीत्यर्थं समस्त भगवद्भक्तानां क्षेमस्थैर्य विजय वीर्य आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थ काम्य मोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं राजद्वारे सकल कार्यानुकूल्यता सिद्ध्यर्थं आध्यात्मिक आदिदैविक आदिभौतिकतापत्रय निवारणार्थं श्री वैद्यनाथेश्वर सन्निधौ महाप्रदोष पूजा किंकर्म करिष्ये तदंग कलशाराधनं करिष्ये कलशाराधनं करिष्ये कलशं गन्धाक्षसपत्रपुष्पैः अभ्यर्च्य हस्तेनाचार्य ॐ कलशस्य मुखे विष्णुः कंठे रुद्रसमाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणा स्मृताः कुक्षोदुसागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथयजुर्वेदः सामवेदोऽथर्वणः अङ्गैः श्रीताः सर्वे कलशाम्बुसमाश्रिताः आयान्तु देवपूजार्थं दुरितक्षयकारकाः गंगे यमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेऽस्मिन् सन्निधिं कुरु इमं मे गंगे यमुने सरस्वती तुतुजद्रस्तोमनुसृतामरुष्ण्या असिक्मियामरुद्धुधे वितस्तया गीये शृणुह्याकुशो मया इत्येतादिभिः कलशोदकमभिमन्त्र्य इत्येतादिभिः कलशोदकम् अभिमन्त्र्य कलशोदकेन पूजोपकरणानि सम्प्रोक्ष्य देवत्वं प्रोक्ष्य आत्मानं च प्रोक्ष्य तत्शेषं विसृज्य आदौ निर्विघ्नता सिद्ध्यर्थं महागणपतिप्रार्थनं करिष्ये सुमुखश्चेकदन्तश्च कपिलो गजकर्णकः लम्बोदरस्य विकटो विघ्नराजो गणाधिपः धूमकेतो गणाध्यक्षः फालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते गणानां त्वा गणपतिं हवामहे कविं कवीनाम् उपविष्टमस्तमं ज्येष्ठराजं ब्रह्मणस्पदा शृण्वन्नोतिभिः सीदसादनम् वसूनां वाचस्पशयक्षन् धिया वा आयज्ञैर्वा रोदस्योः अर्वन्तो वायेरैमन्तः साधु वनुं वाये सुश्रुतोदुः ॐ ऐं श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वलोकं मे सर्वसिद्धिं मे वशमानय स्वाहा महागणपतये नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आवाहनं समर्पयामि सुवर्णखचितरत्न सिंहासनं समर्पयामि पादारविन्दयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यमर्घ्यं समर्पयामि मुखे राजमनमाचमनं समर्पयामि स्नापयामि स्नानम् ॐ मापोहिष्ठामयो भवस्तानभूज्ये ददातन महेरणाय चक्षसे यो वः शिवतमोरतस्तस्य भाजयते नमः उषतीरिव मातरः तस्मादरङ्गमामवो यक्षयाय जिन्मतः
औपचारिका स्नानं समर्पयामि युवं वस्त्राणि मे वसावसाथे युवोरच्छिद्रामन्तवो हसर्गाः अवादिरतमृतानि विश्वाग्रेण मित्रावरुणा सचेते वस्त्रयुग्मं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यः सहजं पुरस्तात् आयुष्यमग्र्यं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः उपवीतं समर्पयामि गन्धद्वारान् नित्यपुष्टाङ्गरीषिणी ईश्वरी सर्वभूतानां तामिमोपवये श्रियं दिव्यपरिमळगन्धानि समर्पयामि आयने ते परायणे आरोहन्तु पुष्पिणीः हृदाश्च पुण्डरीकाणि समुद्रस्य गृहायि मे अलङ्करणार्थे अक्षतानि समर्पयामि माल्यानि च सुगन्धीनि मालित्यादीनि च प्रभो मया दत्तानि पुष्पाणि पूजानि परिगृह्यतां पुष्पमालिकानि समर्पयामि राजी चम्पकपुन्नाग केतकी कुसुमानि च नानाविधानि पुष्पाणि पूजानि परिगृह्यतां पुष्पैः पूजयामि सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः धूमकेतवे नमः गणाध्यक्षाय नमः बालचन्द्राय नमः कुमारगुरवे नमः मूषकवाहनाय नमः ईशपुत्राय नमः सर्वसिद्धिप्रदाय नमः महागणपतये नमः नानाविधनामपूजानि समर्पयामि दशाङ्गमिति धूपम्